श्रीगुरुभ्यो नमः। श्रीवेदान्तदेशिक विरचित दयाशतकस्थः प्रथमश्लोकः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुसारस्रवन्त्येव यन्मूर्त्या शर्करायितम्। आदौ आचार्याः वेङ्कटगिरिं प्रणमन्ति अनेन श्लोकेन। यश्च गिरिः भगवतः निवासस्थानमस्ति तं प्रति प्रपतनं क्रियते। अत्र गिरिः अचेतनः, तं प्रति प्रपतनेन किं प्रयोजनं सेत्स्यति इत्यत्र व्याख्याकारैः कुमारसम्भवात्, कालिदासविरचित कुमारसम्भवात् एकम् उदाहरणं प्रदर्श्यते। दिवाकराद्रक्षति यो गुहासु लीनं दिवा भीतमिवान्धकारं क्षुद्रेऽपि नूनं शरणं प्रपन्ने ममत्तमुच्चैः शिरसां सतीव इति कुमारसम्भवस्य श्लोकोऽयम्। अर्थात् हिमवतः वर्णनावसरे तस्य महिमानम् एवं प्रदर्शयति कविः। अयञ्च हिमवान् आश्रितजनसंरक्षकः इति। तद्यथा यदा सूर्योदयः भवति तदा अन्धकारः नश्यति, अनेन अन्धकारः सूर्यरश्मीनां शत्रुः। अन्धकारः हिमवन्तं प्रार्थयते इति, सूर्योदयं दृष्ट्वा शरणं प्रार्थयते इति। शरणागतरक्षकोऽयं हिमवान् तमन्धकारं स्वस्मिन् अर्थात् स्वस्य गुहासु, पर्वतगुहासु संरक्षति इति कवेः कल्पनात्। भीषण आतपेऽपि पर्वतगुहासु अन्धकारः भवत्येव इति जानीमः वयम्। एवमेव सुबन्धुः वासवदत्ते प्रदीपस्य अधः विद्यमान अन्धकारम् अभिलक्ष्य अन्धकारस्य प्रपतनेन, शरणागतिकरणेन तमन्धकारं स्वपादमूले रक्षति इति दीपः इति अनुभवति। एवमत्र दयाशतकस्य प्रथमश्लोके वेङ्कटगिरिं प्रति प्रपतनं क्रियते, यतोहि भगवान् पापहरणानन्तरमेव अस्मान् रक्षति इति। पापहारी चायं वेङ्कटगिरिरेव। तत् कथमित्युक्तौ वेङ्कटशब्दे वें कट इति भागद्वयं। प्रथमभागस्य पापराशिरर्थः, कटशब्देन तत् दहनक्रिया सूच्यते इति। एवमाहत्य वेङ्कटशब्दः अस्माकं जन्मजन्मान्तरेषु सम्पादित पापराशिं हरति इत्यस्मिन् अर्थे विद्यते। अतः आर्तजनरक्षकात् पूर्वं पापदाहः भवतु इति धिया वेङ्कटाद्रिमेव प्रणमति कविः अत्र। वेङ्कटगिरिः भगवतः दया एव इति अभिवर्णयति दयाशतकस्य प्रथमश्लोके। आदौ श्लोकस्य पदविभागं पश्यामः। श्रीनिवास अनुकम्पया इक्षुसारस्रवन्ती एव यन्मूर्त्या प्रायः शर्करायितं तं गिरिं प्रपद्ये। अत्र गिरिः वेङ्कटाद्रिः, भगवान् इक्षुः, तस्य रसः दया। अयञ्च श्रीनिवासस्य दयारूपा स्रवन्ती नाम एषा नदी, सा च घनीभूय शर्करा राशिः भूत्वा पर्वताकारं प्राप्य गिरिरूपेण प्रादुरभूत् इति सम्भाव्य तमेव गिरिं प्रपद्ये इति कथयति कविः। शर्करामयः शिलामयोऽयं गिरिः। शर्कराभूतो गिरिः शिखरस्थं श्रीनिवासं स्वादयति इव। प्रायः
इति भूयो भूयः इत्यस्मिन् अर्थे अत्र प्रयुक्तः इति पूर्वाचार्याणां मतम्। अन्यः कश्चन विशेषार्थः व्याख्याकारैः उच्यते। भगवतः पर, व्यूह, विभव, अर्चा इति चतुर्विधानि रूपाणि प्रसिद्धानि। एतेषां चतुर्णामपि उल्लेखः अत्र दृश्यते इति। आहत्य भगवान् रसमयः इक्षुः, तस्य रसः नदीरूपः, तच्च राशीभूय गिरिरूपेण समभवत्, शर्करागिरिरूपेण समभवत्। तं गिरिं वन्दे इति अस्य श्लोकस्य तात्पर्यम्। मधुमयोऽयम् इक्षुः पररूपं, तस्य रसः व्यूहरूपं, तस्य प्रवाहः रामकृष्णादि अवताररूपं विभवं, तदेव घनीभूय पर्वतायते इति अनुभवति कविः। एवमत्र श्लोकावगमनं सुलभमेव, किन्तु पूर्वाचार्याणां व्याख्याकाराणाम् आत्मानुभवः अत्र विशिष्यते। सूक्ष्मार्थाः दृष्टिगोचराः भवन्ति, तेन रसास्वादः वर्धते इत्यत्र नास्ति संशयः। अग्रिमश्लोकस्य अर्थः अग्रे पश्यामः। निगमान्तमहादेशिकाय नमः। प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुसारस्रवन्त्येव यन्मूर्त्या शर्करायितम्।